ओम नमो भगवते वासुदेवाय। श्री नारायण कवचम। प्रिय भक्तों, आज हम आपके लिए जगत के पालनहार भगवान श्री हरि नारायण का अत्यंत ही चमत्कारी तथा महाशक्तिशाली श्री नारायण कवच श्रवण कराने जा रहे हैं, जिसे श्रवण करने से सृष्टि के हर असंभव कार्य आसानी से संभव हो जाते हैं तथा जीवन से बड़े विपत्ति, बड़े से बड़े रोग, बड़े से बड़े भयों से आसानी से मुक्ति मिल जाती है। जीवन के हर क्षेत्र में सफलता प्रदान करने वाला यह पावन कवच भगवान श्री हरि नारायण की कृपा बरसाने वाला है। तो पूर्ण समर्पण भाव से भगवान श्री हरि नारायण के परम पावन चरण कमलों में प्रणाम करते हुए इस पावन कवच को आप सभी भक्त नित्य श्रद्धा और भक्ति के साथ में प्रतिदिन श्रवण करें। आपके जीवन से सारे कष्ट, सारी बाधाएं दूर अवश्य हो जाएंगी और आपका जीवन सुखमय, मंगलमय, धन धान्य से, संपत्ति से भरपूर हो जाएगा। आइए पूर्ण समर्पण भाव से शरणागति के साथ में श्रवण करते हैं। ओम श्री गणेशाय नमः। ओम नमो नारायणाय। श्री नारायण कवचम। राजोवाच यया वृत्ता सहस्राक्षः सवाहन नृपुसैनिकान् क्रीडिन्यो विनिर्जित्य त्रिलोक्या बुभुजे स्त्रियं भगवंस्तन्ममाख्याहि वर्म नारायणात्मकं यथा ततायनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु। विश्वरूपवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नह्येद्भयागते पादयोर्जानुनोरुर्वो रुद्रे हृद्यथोरसि मुखेश्वरस्यानुपूर्व्या ओंकारादिनिविन्यसेत्। ओम नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं लङ्घुलङ्गुष्टपर्वसु न्यसेद्धृदय ओंकारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये हड़कारं शिखयादसेत् वेकारं नेत्रयोरिञ्जान् नकारं सर्वसन्धिषु मकारं मस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फलं तन्तस् सर्वदिक्षु विनिर्दिशेत्। ओम विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तपो मूर्ति मंत्रमुदाहरेत्। ओम हरिर्विदद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मा पदगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पासां दधानुष्टुगुडुष्टबाहु जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवां नो व्यात् त्रिविक्रमाख्येवतु विश्वरूपः दुर्गेषु टव्याजिमुखादिशत् प्रभु पायाणि सिंहो श्रीयुथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्नपतंश गर्भाः रक्षत्कसौ माध्वनियज्ञकल्पः सदंष्ट्रयोनीतधरो वराः रामो त्रिकूटेष्वथ विप्रवासे स लक्ष्मणो व्याद्वार्ताग्रजोष्मान्
मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दष्टस्तयोगात् योगिनाथः पायात् गणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाध्यर्षि सामां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तात् कूर्मो हरिमां निर्यातशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोगादवताज्जनान्तात् बलोगणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातु धर्मावनायोर्कृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गमात्तवेणु नारायणः प्राणमुदात्तशक्तिर्मध्यन्दिने विष्णुरिन्द्रपाणिः देवो परायणे मधोग्रधन्वा सायं कृधामावतु माधवो माम् दोषे ऋषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रि ईशा प्रत्युष ईशो श्रीधरो जनार्दनः दामोदरो व्याजनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्निलतगमिनेमि ब्रह्मतत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसैन्यमाशु कक्षं यथावत् सपूतासः गदेशनिस्पर्शन विश्वलिङ्गे निष्पिण्डिजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णचूर्णयारिन् त्वं यातु धानं प्रमथः प्रेतमात्र पिशाच विप्रग्रहघोरदृष्टिं धरेन्द्रविद्यावै कृष्णपूरितो भीमस्तनेरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवदारिसैन्यं मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मं छतचन्द्रछादय दिशां घोनां हर पापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतेभ्यो नभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तो वश्छन्दो मयः प्रभु रक्षतु शेषकृच्छेभ्यो विश्वक्सेना स्वनामभिः सर्वापर्व्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सत्सत्ययत् सत्येनानेन नः सर्वे यान्तु न समुपद्रवाः यथैकात्म्यानुभावानां विकल्परहिता स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदसमन्तात् दन्तर्भैरभगवान् नारसिंह प्रहापयं लोकभयं स्वनेन स्वतेजसा गृष्टसमस्ततेजा मघवन्यदमाख्यातं वर्मनारायणात्मकं विजिष्य सञ्जसायेन दंसितो सुरयूथपाम् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परा वा संस्पृशेत् सद्या साध्वसात् सा विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च करेचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्विजः योगधारणया स्वाङ्गं जहौसा मूर्धन्यनि तस्योपरि विमानेन गन्धर्वपति एकदा ये चित्रर्था स्त्रीर्भिव्रतो यत्र द्विजक्षया गगनान्यन्पतस्सद्या सविमानो ह्यवाक्षरा सावालिखिल्यवचनादस्थीन्यादाय विस्मतः
प्राची सरस्वत्यां स्नात्वादां स्वमन्वगात्। श्रीशुकोवाच यैदं शृणुयात् काले यो धारयत् चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाच्च तत्क्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृगेश्वरान्। श्रीनारायणार्पणमस्तु। राजोवाच यया वृत्ता सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडिन्यो विनिर्जित्य त्रिलोक्या बुभुजे स्त्रियं। भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु। विश्वरूपवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नह्येद्भयागते पादयोर्जानुनोरुर्वो रुद्रे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या लोङ्कारादीनिविन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं तथा कुर्यात् द्वादशाक्षरविद्यया। प्रणवादियकारान्तं लङ्दङ्गुलङ्गुष्टपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि। सकारं तु भ्रुवोर्मध्ये हळकारं शिखयादिसेत्। वेकारं नेत्रयोरिञ्जान् नकारं सर्वसन्धिषु। मकारं मस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा। सविसर्गं फलं तन्तस् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत्। ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्ति मन्त्रमुदाहरेत्। ॐ हरिर्विदद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मा पतगेन्द्रपृष्ठे। दरारिचरमासि गदेषु चाप पाषाणदधानुष्टुगुडोष्टबाहु। जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटुवां नो व्यात् त्रिविक्रमाख्येवतु विश्वरूपः। दुर्गेषु टव्याजिमुखादिशु प्रभु पायाणसिंहो श्रीयुतपारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्नपतंश गर्भाः। रक्षत्तसौ माध्वनियज्ञकल्पः सदंष्ट्रयोनीतधरो वराः। रामो त्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याध्वर्ताग्रजोष्मान्। मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दस्तस्तयोगादथ योगनाथा पायाद्गणेशः कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवाध्यशीषा मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तात् कूर्मो हरिं मां निर्यातशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशभो निर्जितात्मा। यज्ञश्च लोकादवताज्जनान्तात् बलोगणात् क्रोधवसादहीन्द्रः। द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात्। कल्किः कले कालमलात् प्रपातु धर्मावनायोर्कृतावतारः। मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गमात्तवेणु। नारायणः प्राणोदात्तशक्तिर्मध्यन्दिने विष्णुरिन्द्रपाणिः। देवो परायणे मधो गृधन्वा सायं कृधावावतु माधवो मां।
दोषे ऋषिकेश उतार्धरात्रे निशीथ एको अति पद्मनाभः श्रीवत्सधामा पररात्रि ईशा प्रत्युष ईशो श्रीधरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्निलतगमिनेमि ब्रह्मतत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसैन्यमाशु कक्षं यथावत् सकोतासः गदेशनिस्पर्शन विष्पुलिङ्गे निष्पिण्डि निष्पिण्डिजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णचूर्णयारिन् त्वं यातुधानं प्रमथः प्रेतमात्र पिशाच विप्रग्रहघोरदृष्टिं धरेन्द्रविद्यावै कृष्णपूरितो भीमस्तनेरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यं मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मञ्छतचन्द्रछादय दिशां घोनां हर पापचक्षुषां यन्नो भयं ग्रहेभ्यो केतुभ्यो नभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तो वश्छन्दो मयः प्रभु रक्षतु शेषकृच्छेभ्यो विश्वक्सेना स्वनामभिः सर्वापर्व्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सत्सत्ययत् सत्येनानेन नः सर्वे यान्तु न समुपद्रवाः यथैकात्म्यानुभावानां विकल्परहिता स्वयं भूषणा युधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्तात् दन्तर्भैर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजा मघमन्यदमाख्यातं वर्मनारायणात्मकं विजिष्य सञ्जसायेन दंसितो सुरयूथपाम् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परा वा संस्पृशेत् सद्य साध्वसात् सा विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च करेचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्रजः योगधारणया स्वाङ्गं जहौसा मूर्धन्यनि तस्योपरि विमानेन गन्धर्वपति एकदा ये चित्रर्था स्त्रीर्भिव्रतो यत्र दजक्षया गगनान्यन्पतस्यद्य सविमानो ह्यवाक्षरा सावालिखिल्यवचनादस्थीन्यादाय विस्मतः प्राची सरस्वत्यां स्नात्पादां स्वमन्वगात् श्रीशुकोवाच यैदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्च तत्क्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृगेश्वरान् श्रीनारायणार्पणमस्तु। राजोवाच यया सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडिन्यो विनिर्जित्य त्रिलोक्या बुभुजे स्त्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथायनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्मः तदिहैकमनाः शृणु।
विश्वरूपवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भयागते पादयोर्जानुनोरुर्वो रुद्रे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या लोङ्कारादिनिविन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं लङ्दङ्गुलङ्गुष्टपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये हळकारं शिखयादसेत् वेकारं नेत्रयोरिञ्जान् नकारं सर्वसन्धिषु मकारं मस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फलं तन्तः सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तपोमूर्ति मन्त्रमुदाहरेत् ॐ हरिर्विदद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मा पदगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाषाणदधानुष्टुगुडोष्टबाहु जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवां नो व्यात् त्रिविक्रमाख्येवतु विश्वरूपः दुर्गेषु टव्याजिमुखादिशु प्रभु पायाणसिंहो श्रीयुतपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्नपतंश्च गर्भाः रक्षत्तसौ माध्वनियज्ञकल्पः सदंष्ट्रयोनीतधरो वराः रामो त्रिकूटेष्वतविप्रवासे स लक्ष्मणो व्याद्वार्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरस्य हासात् दस्तस्तयोगादथ योगिनाथ पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाध्यशीषा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तात् कूर्मो हरे मां निर्यातशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशुभो निर्जितात्मा यज्ञश्च लोगादवताज्जनान्तात् बलोगणात् क्रोधवसादिहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातु धर्मावनायोर्कृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गमात्तवेणु नारायणः प्राणमुदात्तशक्तिर्मध्यन्दिने विष्णुरीन्द्रपाणिः देवो परायणे मधो गृधन्वा सायं कृधामावतु माधवो मां दोषे ऋषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रि ईशा प्रत्युष ईशोषिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्निलतगमिनेमि ब्रह्मतत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसैन्यमाशु कक्षं यथावत् सपूतासः गदेशनिस्पर्शन विश्वलिङ्गे निष्पिण्डिजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णचूर्णयारि त्वं यातु धानं प्रमथः प्रेतमात्र पिशाच विप्रग्रहघोरदृष्टिं धरेन्द्रविद्यावै कृष्णपूरितो भीमस्तनेरेर्हृदयानि कम्पयन् त्वं तिग्मधाराशूरारिसैन्यं मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मञ्छतचन्द्रछादय दिशां घोनां हरपापचक्षुषां यन्यो भयं ग्रहेभ्यो भूत् केतुभ्यो नभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो
भूतेभ्योऽव्य एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तो वश्छन्दो मया प्रभु रक्षतु शेषकृत्येभ्यो विश्वक्सेना स्वनामभिः सर्वापर्व्यो हरेर्नाम रूपया न युधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सत्सत्ययत् सत्येनानेन नः सर्वे यान्तु न समुपद्रवाः यथैकात्म्यानुभावानां विकल्परहिता स्वयं भूषणा युधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्तात् दन्तर्भैर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन सतेजसा ग्रस्तसमस्ततेजा मघवन्यदमाख्यातं वर्मनारायणात्मकं विरिष्य सञ्जसायेन दंसितो सुरयूथपाम् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परा वा संस्पृशेत् सद्य साध्वसात् सा विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च करेचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्रजः योगधारणया स्वाङ्गं जहसा मूर्धन्यनि तस्योपरि विमानेन गन्धर्वपति एकदा ये चित्रर्था स्त्रीर्भिव्रतो यत्र द्विजक्षया गगनान्यन्पतस्यद्य सविमानो ह्यवाक्षरा सावालिखिल्यवचनादस्थीन्यादाय विस्मितः प्राची सरस्वत्यां स्नात्पादां स्वमन्वगात् श्रीशुकोवाच यैदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृगेश्वरान् श्रीनारायणार्पणमस्तु। राजोवाच यया वृत्ता सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडिन्यो विनिर्जित्य त्रिलोक्या बुभुजे स्त्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुकोवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु विश्वरूपवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भयागते पादयोर्जानुनोरुर्वो रुद्रे हृद्यथोरसि मुखेश्वरस्यानुपूर्व्या लोङ्कारादीनिविन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं लङ्दङ्गुलङ्गुष्टपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये हळकारं शिखयादसेत् वेकारं नेत्रयोरिञ्जान् नकारं सर्वसन्धिषु मकारं मस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फलं तन्तस् सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत्
ध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तपो मूर्ति मन्त्रमुदाहरेत्। ॐ हरिर्विदद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मा पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापा पाषाणदधानुष्टुगुडुष्टबाहु जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवां नो व्यात् त्रिविक्रमाख्येवतु विश्वरूपः दुर्गेषु टव्याजिमुखादिशु प्रभु पायाणसिंहो श्रीयुतपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्नपतंश गर्भाः रक्षत्तसौ माध्वनियज्ञकल्पः सदंष्ट्रयोनीतधरो वराः रामो त्रिकूटेष्वथ विप्रवासे स लक्ष्मणो व्याध्वर्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दस्तस्तयोगादथ योगिनाथा पायाद्गुणेशा कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाध्यर्षिषा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तात् कूर्मो हरे मां निर्यातशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशुभो निर्जितात्मा यज्ञश्च लोगादवताज्जनान्तात् बलोगणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमूलात् प्रपातुः धर्मावनायोर्कृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गमात्वेणु नारायणः प्राणमुदात्रशक्तिर्मध्यन्दिने विष्णुरीन्द्रपाणिः देवो परायणे मधोग्रधन्वा सायं कृधामावतु माधवो मां दोषे ऋषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रि ईशा प्रत्युष ईशोषिधरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्निलतगमिनेमि ब्रह्मतत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसैन्यमाशु कक्षं यथावात् सपूतासः गदेशनिस्पर्शन विश्वलिङ्गे निष्पिण्डिजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णचूर्णयारिन् त्वं यातु धानप्रमथप्रेतमात्र पिशाच विप्रग्रहघोरदृष्टिन् धरेन्द्रविद्यावै कृष्णपूरितो भीमस्तनेरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यं मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मञ्छतचन्द्रछादय दिशां घोनां हर पापचक्षुषां यन्नो भयं ग्रहेभ्यो केतुभ्यो नभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तो वश्छन्दो मयः प्रभु रक्षतु शेषकृच्छेभ्यो विश्वक्सेना स्वनामभिः सर्वापर्व्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सत्सत्ययत् सत्येनानेन नः सर्वे यान्तु न समुपद्रवाः यथैकात्म्यानुभावानां विकल्परहिता स्वयं भूषणा युधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्दुमदसमन्तात् दन्तर्भैर्भगवान् नारसिंह प्रहापयं लोकभयं स्वनेन
सतेजसाग्रस्तसमस्ततेजा मघवन्यदमाख्यातं वर्मनारायणात्मकं विजिष्य सञ्जसायेन दंसितो सुरयूथपाम् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परा वा संस्पृशेत् सद्या साध्वसात् सा विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च करेचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्रजः योगधारणया स्वाङ्गं जहौसा मूर्धन्यनि तस्योपरि विमानेन गन्धर्वपति एकदा ये चित्रर्था स्त्रीर्भिव्रतो यत्र द्विजक्षया गगनान्यन्पतस्यद्य सविमानो ह्यवाक्षरा सावालिखिल्यवचनादस्थीन्यादाय विस्मितः प्राची सरस्वत्यां स्नात्पादां स्वमन्वगात् श्रीशुकोवाच यैदं शृणुयात् काले यो धारयत् चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृगेश्वरान् श्रीनारायणार्पणमस्तु। राजोवाच यया वृत्ता सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडिन्यो विनिर्जित्य त्रिलोक्या बुभुजे स्त्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्मः तदिहैकमनाः शृणु। विश्वरूपवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भयागते पादयोर्जानुनोरुर्वो रुद्रे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादिनिविन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं लङ्दङ्गुलङ्गुष्टपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये हळकारं शिखयादिसेत् वेकारं नेत्रयोरिञ्जान् नकारं सर्वसन्धिषु मकारं मस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फलं तन्तस् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तपोमूर्ति मन्त्रमुदाहरेत्। ॐ हरिर्विदद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मा पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाषाणदधानुष्टुगुडोष्टबाहु जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवां नो व्यात् त्रिविक्रमाख्येवतु विश्वरूपः दुर्गेषु टव्याजिमुखादिशु प्रभु पायाणसिंहो श्रीयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्नपतंश्च गर्भाः रक्षत्तसौ माध्वनियज्ञकल्पः सदंष्ट्रयोनीतधरो वराः रामो त्रिकूटेष्वतविप्रवासे स लक्ष्मणो व्याद्भर्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरस्य हासात् दस्तस्तयोगादथ योगनाथ
पाया गुणेश कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाध्यर्षि सामां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तात् कूर्मो हरिर्मां निर्यातशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाभयादृशभो निर्जितात्मा यज्ञश्च लोगादवताज्जनान्तात् बलोगणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातु धर्मावनायोर्कृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गमात्वेणु नारायणः प्राणोदात्तशक्तिर्मध्यन्दिने विष्णुरीन्द्रपाणिः देवो परायणे मधो कृधन्वा सायं कृधामावतु माधवो मां दोषे ऋषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशा प्रत्युष ईशोषिधरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्निलतगमिनेमि ब्रह्मतत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसैन्यमाशु कक्षं यथावत् सकोतासः गदेशनिस्पर्शन विष्फुलिङ्गे निष्पिण्डिजितप्रयासी कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णचूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्र पिशाच विप्रग्रहघोरदृष्टीन् धरेन्द्रविद्यावैकृष्णपूरितो भीमस्वनेरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यं मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मञ्छतचन्द्रछादय दिशां घोनां हर पापचक्षुषां यन्नो भयं ग्रहेभ्यो केतुभ्यो नभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तो वश्छन्दो मयः प्रभु रक्षतु शेषकृच्छेभ्यो विश्वक्सेना स्वनामभिः सर्वापर्व्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सत्सत्ययत् सत्येनानेन नः सर्वे यान्तु न समुपद्रवाः यथैकात्म्यानुभावानां विकल्परहिता स्वयं भूषणा युधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्तात् दन्तर्भैर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वर्मनारायणात्मकं विजिष्य सञ्जसायेन दंसितो सुरयूथपाम् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परा वा संस्पृशेत् सद्या साध्वसात् सा विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च करेचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्रजः योगधारणया स्वाङ्गं जहौसा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपति एकदा ये चित्रर्था स्त्रीर्भिव्रतो यत्र द्विजक्षया गगनान्यन्पतस्यद्या सविमानो ह्यवाक्षरा सावालिखिल्यवचनादस्थीन्यादाय विस्मितः
प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुकोवाच यैदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृगेश्वरान्। श्रीनारायणार्पणमस्तु। राजोवाच यया वृत्ता सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडिन्यो विनिर्जित्य त्रिलोक्या बुभुजे स्त्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु। विश्वरूपवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नह्येद्भयागते पादयोर्जानुनोरुर्वो रुद्रे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या लोङ्कारादिनिविन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं लङ्दङ्गुलङ्गुष्टपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये हळकारं शिखयादसेत् वेकारं नेत्रयोरिञ्जान् नकारं सर्वसन्धिषु मकारं मस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फलं तन्तस् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तपोमूर्ति मन्त्रमुदाहरेत्। ॐ हरिर्विदद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मापतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाषाणदधानोष्टगुडोष्टबाहु जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवां नो व्यात् त्रिविक्रमाख्येवतु विश्वरूपः दुर्गेषु टव्याजिमुखादिशु प्रभु पायाणि सिंहो श्रीयुतपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्नपतंश्च गर्भाः रक्षत्तसौ माध्वनियज्ञकल्पः सदंष्ट्रयोनीतधरो वराः रामो त्रिकूटेष्वतविप्रवासे स लक्ष्मणो व्याद्वार्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दस्तस्तयोगादथ योगिनाथ पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाध्यर्षि सा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तात् कूर्मो हरे मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोगादवताज्जनान्तात् बलोगणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातु धर्मावनायोर्कृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गमात्तवेणु नारायणः प्राणमुदात्तशक्तिर्मध्यन्दिने विष्णुरिन्द्रपाणिः देवो परायणे मधो गृधन्वा सायं कृधामावतु माधवो मां
दोषे ऋषिकेश उतार्धरात्रे निशीथ एको अति पद्मनाभः श्रीवत्सधामा पररात्रि ईशा प्रत्युष ईशु श्रीधरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्निलतिकमिनेमि ब्रह्मतत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसैन्यमाशु कक्षं यथावत् सपोतासः गदेशन स्पर्शन विश्वलिंगे निष्पिंडि निष्पिंडिजितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहांश्चूर्णचूर्णयारि त्वं यातु धानप्रमथ प्रेतमात्र पिशाच विप्रग्रहघोरदृष्टिं धरेन्द्रविद्यावै कृष्णपूरितो भीमस्तनेरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यं मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मञ्छतचन्द्रछादय दिशां घोनां हर पापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतेभ्यो नभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तो वश्छन्दो मयः प्रभु रक्षतु शेषकृच्छेभ्यो विश्वक्सेना स्वनामभिः सर्वापर्व्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सत्सत्ययत् सत्येनानेन नः सर्वे यान्तु न समुपद्रवाः यथैकात्म्यानुभावानां विकल्परहिता स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्दमदसमन्तात् दन्तर्भैरभगवान् नारसिंह प्रहापयं लोकभयं स्वनेन स्वतेजसा कृष्टसमस्ततेजा मघवन्यदमाख्यातं वर्मनारायणात्मकं विजिष्य सञ्जसायेन दंसितो सुरयूथपाम् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परा वा संस्पृशेत् सद्या साध्वसात् सा विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च करचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्रजः योगधारणया स्वाङ्गं जहौसा मूर्धन्यनि तस्योपरि विमानेन गन्धर्वपति एकदा ये चित्रर्था स्त्रीर्भिव्रतो यत्र द्विजक्षया गगनान्यन्पतस्यद्या सविमानो ह्यवाक्षरा सावालिखिल्यवचनादस्थीन्यादाय विस्मितः प्राची सरस्वत्यां स्नात्पादां स्वमन्वगात् श्रीशुकोवाच यैदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृगेश्वरान् श्रीनारायणार्पणमस्तु। राजोवाच यया वृत्ता सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडिन्यो विनिर्जित्य त्रिलोक्या बुभुजे स्त्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु
विश्वरूपवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भयागते पादयोर्जानुनोरुर्वो रुद्रे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या लोङ्कारादीनिविन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं तथा कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं लङ्दङ्गुलङ्गुष्टपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये हळकारं शिखयादसेत् वेकारं नेत्रयोरिञ्जान् नकारं सर्वसन्धिषु मकारं मस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फलं तन्तस् सर्वदिक्षु विनिर्देशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्ति मन्त्रमुदाहरेत् ॐ हरिर्विदद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मा पदगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाषाणदधानोष्टगुडोष्टबाहु जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवां नो व्यात् त्रिविक्रमाख्येवतु विश्वरूपः दुर्गेषु टव्याजिमुखादिषु प्रभु पायाणसिंहो श्रीयुतपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेतुन्नपतंश गर्भाः रक्षत्तसौ माध्वनियज्ञकल्पः सदंष्ट्रयोनीतधरो वराः रामो त्रिकूटेष्वतविप्रवासे स लक्ष्मणो व्याद्भर्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दस्तस्तयोगादथ योगिनाथा पायाद्गणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाध्यर्षि मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तात् कूर्मो हरिर्मां निर्यातशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशुभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलोगणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमूलात् प्रपातु धर्मावनायोर्कृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गमात्तवेणु नारायणः प्राणोदात्तशक्तिर्मध्यन्दिने विष्णुरीन्द्रपाणिः देवो परायणे मधो कृधन्वा सायं कृधामावतु माधवो मां दोषे ऋषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रि ईशा प्रत्युष ईशोषिधरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्निलतिग्मिनेमि ब्रह्मतत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धिरिसैन्यमाशु कक्षं यथावात् सपोतासः गदेशनिस्पर्शन विश्वलिङ्गे निष्पिण्डिजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णचूर्णयारिन् त्वं यातु धानप्रमथप्रेतमात्र पिशाच विप्रग्रहघोरदृष्टिं दरेन्द्रविद्यावै कृष्णपूरितो भीमस्वनेरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शूरारिसैन्यं मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मं छतचन्द्रछादय दिशां घोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो
केतुभ्यो नभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तो मयः प्रभु रक्षतु शेषकृच्छेभ्यो विश्वक्सेना स्वनामभिः सर्वापर्व्यो हरेर्नाम रूपया न युधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सत्सत्ययत् सत्येनानेन नः सर्वे यान्तु न समुपद्रवाः यथैकात्म्यानुभावानां विकल्परहिता स्वयं भूषणा युधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्तात् दन्तर्भैर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन सतेजसा ग्रस्तसमस्ततेजा मघवन्यदमाख्यातं वर्मनारायणात्मकं विजिष्य सञ्जसायेन दंसितो सुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परा वा संस्पृशेत् सद्य साध्वसात् सा विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च करेचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्विजः योगधारणया स्वाङ्गं जहौसा मूर्धन्यनि तस्योपरि विमानेन गन्धर्वपति एकदा ये चित्रर्था स्त्रीर्भिव्रतो यत्र द्विजक्षया गगनान्यन्पतस्सद्य सविमानो ह्यवाक्षरा सावालिखिल्यवचनादस्थीन्यादाय विस्मितः प्राची सरस्वत्यां स्नात्पादां स्वमन्वगात् श्रीशुकोवाच यैदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृगेश्वरान् श्रीनारायण